संस्कृत ई-पी-जी पाठशालायां भवतीनां च हार्दिकं स्वागतम्। अहमस्मि डॉक्टर शिवशंकरमिश्रः, उत्तराखण्डप्रान्तस्य कोटद्वारनगरस्थ राजकीयस्नातकोत्तरमहाविद्यालयस्य संस्कृतविभागाध्यक्षः। अद्य तर्कसंग्रह ग्रन्थस्य अनुमानप्रमाणविषयम् अभिलक्ष्य अहम् अध्यापयिष्ये। भवन्तः सर्वेपि जानन्ति यत् न्यायदर्शने वैशेषिकदर्शने च प्रमाणस्य अत्यन्तं महत्त्वमस्ति। प्रायः सर्वेषु भारतीयदर्शनेषु प्रमाणविषये भूयसी चर्चा प्राप्यते। न्यायदर्शने चत्वारि प्रमाणानि प्रसिद्धानि प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति सूत्रनिर्देशात्। तत्र प्रथमं यत् प्रमाणं प्रत्यक्षप्रमाणं तद्विषये पूर्वं प्रतिपादितम्। इदानीम् अनुमानप्रमाणविषये विचारः क्रियते। अनुमानप्रमाणस्य प्रमाणेषु सर्वश्रेष्ठतमत्वं प्रसिद्ध्यति, यतः अस्माकं जीवने अनुमानप्रमाणस्य महत्तमं योगदानं विद्यते। अस्माकं जीवने याः क्रियाः भवन्ति, यानि कार्याणि अस्माभिः सम्पाद्यन्ते, तानि सर्वाणि कार्याणि अनुमानप्रमाणेन नियन्त्रितानि भवन्ति। अस्माकं सकलमपि कार्यम् अनुमानप्रमाणेन नियन्त्रितं। किमधिकम्, अस्माकं पठनं, पाठनं, लेखनं, गमनं, चलनं, शयनं, भोजनं सर्वमपि अनुमानेन नियन्त्रितम्। एतस्मिन् अनुमानप्रमाणेन किं ज्ञानम् अपेक्षितम्? अत्र सर्वप्रथमम् अनुमानस्य किं लक्षणम्? अनुमितिकरणम् अनुमानं। सा च अनुमितिः परामर्शजन्या। अतः अत्र अनुमितिज्ञानाय परामर्शस्य ज्ञानम् अपेक्षितं भवति। ततोपि पूर्वं व्याप्तेः ज्ञानं, ततः अपि पूर्वं पक्षधर्मतायाः ज्ञानं, पक्षधर्मताज्ञानानन्तरं व्याप्तिज्ञानानन्तरं परामर्शज्ञानानन्तरमेव अनुमितिः सम्भवति। व्याप्तिस्तावत् यत्र यत्र हेतुः तत्र तत्र साध्यम् इति व्याप्तिः। अस्य व्याप्तिविशिष्टवैशिष्ट्यावगाहि ज्ञानं परामर्शः भवति। व्याप्तिपरामर्शज्ञानानन्तरम् अनुमितेः ज्ञानं भवति। इयमनुमितिः यदा परस्मैकृते परार्थानुमितिः करणीया भवति, तदा परेषां कृते अनुमितेः सम्पादनार्थं पञ्चावयववाक्यानाम् आवश्यकता भवति। प्रतिज्ञा, हेतु, उदाहरण, उपनय, निगमन एतेषां प्रतिज्ञादि पञ्चावयववाक्यानां निरूपणद्वारा परेषां कृते अनुमितिः क्रियते। सा च अनुमितिः द्विविधा, स्वार्थानुमितिः, परार्थानुमितिः। परेषाम् अनुमितिसम्पादनार्थं पञ्चावयववाक्यानाम् आवश्यकता भवति। एतस्मिन् अनुमानप्रमाणे हेतूनामपि ज्ञानं परमावश्यकं। तच्च हेतुः त्रिविधम्: अन्वयव्यतिरेकी, केवलव्यतिरेकी, केवलान्वयी। एतेषां त्रयाणां हेतूनामपि ज्ञानं परमावश्यकं भवति। अतः प्रतिज्ञादिपञ्चावयववाक्यानाम् अन्वयव्यतिरेकी, केवलान्वयी, केवलव्यतिरेकी इति त्रिविधलिङ्गानाम्, अथ च पक्षधर्मता, व्याप्ति, परामर्शज्ञानानाम् अस्मिन् प्रपत्रे पाठनीयं भविष्यति। न्यायमते प्रमाणानि चत्वारि: प्रत्यक्षप्रमाणम्, अनुमानप्रमाणम्, उपमानप्रमाणम्, शब्दप्रमाणं च। अत्र प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति महर्षिगौतमविरचितं न्यायसूत्रं निदर्शनम्। प्रत्यक्षप्रमायाः करणं प्रत्यक्षप्रमाणम्, अनुमितेः करणम् अनुमानम्, अनुपश्चात् अनन्तरं मितिः ज्ञानं। प्रत्यक्षप्रमाणेन कस्यचित् पदार्थस्य ज्ञानात्
अनन्तरं तत्सम्बन्धिनः पदार्थान्तरस्य ज्ञानम् अनुमितिः भवति। यथा पर्वते धूमप्रत्यक्षानन्तरं तस्मिन् एव पर्वते तद्धूमसम्बन्धी तद्धूमव्यापको वह्निः अस्ति इति यद् ज्ञानं लभ्यते सा अनुमितिः। सा च अनुमितिः परामर्शाव्यवहितोत्तरकाले जायते। अतएव परामर्शजन्यज्ञानम् अनुमितिः इति उच्यते। व्याप्तिप्रकारकपक्षधर्मता ज्ञानं परामर्शः। प्रत्यक्ष कार्य ज्ञान विषयं दृष्ट्वा तत्सम्बन्धिकरणज्ञानम् अनुमितिः। यथा वह्निकारणजन्य धूमकार्यं दृष्ट्वा धूमसम्बन्धी अप्रत्यक्षकारण वह्निज्ञानम् अनुमितिः भवति। सामान्यरूपेण कार्यं दृष्ट्वा कारणम् अनुमीयते। एतदेव सांख्यप्रक्रिया। महदादिकार्यं दृष्ट्वा तत्कारणं मूलप्रकृतिः प्रधानम् अनुमीयते। प्रथमं पक्षधर्मताज्ञानं, ततः व्याप्तिस्मरणं, ततः परामर्शज्ञानं, परामर्शानन्तरं च अनुमितिः। सा च अनुमितिः पक्षे व्याप्यः इति ज्ञानात् पक्षे साध्यम् इत्याकारिका। पक्षो व्याप्यवान् इति ज्ञानात् पक्षः साध्यवान् इत्याकारिका भवति। तथा च अनुमितौ पक्षधर्मताज्ञानं, व्याप्तिस्मरणं, परामर्शज्ञानं च एतत् त्रयम् अपेक्षितं भवति। न्यायमते अनुमिते इयं प्रक्रिया। असकृतवारं वह्निधूमयोः साहचर्यं विलोक्य वह्निबोधकः धूमः इति सिद्ध्यति। तथा च वह्निं विना धूमः न तिष्ठति इति व्याप्तिज्ञानं भवति। तथा च पर्वतादौ अखण्डमूलावच्छिन्न धूमरेखां दृष्ट्वा वह्निव्याप्यो धूमः अर्थात् वह्निं विना अविद्यमानो धूमः दृश्यते। अतएव वह्निव्याप्यः धूमः इति व्याप्तिज्ञानं भवति। वह्निव्याप्यः धूमः पर्वते दृश्यते, अतः वह्निव्याप्यः धूमः इति ज्ञानानन्तरं वह्निव्याप्यधूमवान् पर्वतः इति विशिष्टज्ञानं भवति। अयमेव व्याप्तिप्रकारकपक्षधर्मता ज्ञानं परामर्शः। ततः परं वह्निमान् पर्वतः इत्यनुमितिः भवति। प्रथमक्षणे धूमदर्शनम्, अनन्तरं द्वितीयक्षणे व्याप्तिस्मरणम्। अयमेव वह्निव्याप्यो धूमः इति व्याप्तिस्मरणं। ततः परं तृतीयक्षणे वह्निव्याप्यधूमवान् पर्वतः इति परामर्शः। तस्मिन् तृतीयक्षणे प्रथमक्षणे यद् धूमदर्शनं तत् तृतीयक्षणे विनष्टम्। अतः द्वितीयक्षणे यद् व्याप्तिस्मरणं तदेव परामर्शव्यापारद्वारा पर्वतः वह्निमान् इत्यनुमितिं करणम्। अतः अनुमितिकरणम् अनुमानम् इति सिद्धं भवति। अनुमानं व्याप्तिज्ञानम् इति पर्यायः। सामान्यतः व्यापारवद् असाधारणं कारणं करणं भवति। यथा काष्ठछेदनकार्यं प्रति उद्यपन निपतन व्यापारद्वारा कुठारः करणं भवति, तथैव परामर्शव्यापारद्वारा अनुमितिं प्रति अनुमानं करणं भवति। किन्तु तर्कसङ्ग्रहकाराः अन्नम्भट्टपादाः लिङ्गपरामर्शो अनुमानम् इति यद् वदन्ति तत्र तात्पर्यं यद् अव्यवहितोत्तरक्षणं कार्यं जन्यते तदपि करणम् इति ज्ञायते। पक्षधर्मतायाः किं स्वरूपम् इति विषये उच्यते। व्याप्यस्य पर्वतादिवृत्तित्वं पक्षधर्मता, तच्च धूमवान् पर्वत इति। व्याप्यो नाम व्याप्त्याश्रयः, स च धूमादिरेव। तस्य पर्वतादिवृत्तित्वं पक्षधर्मतेत्यर्थः।
पक्षता एव पक्षधर्मता व्याप्यस्य पर्वतादिवृत्तित्वं पक्षधर्मता इति तर्कसंग्रहे अन्नम्भट्टपादः। तथा हि प्रथमं तावत् कश्चित् पुरुषो भूयो दर्शनेन महानसादौ यत्र धूमः तत्र वह्निः इति धूमे वह्निव्याप्तिं गृह्णाति। पश्चात् स एव पुरुषः क्वचित् पर्वतादौ अवच्छिन्नमूलां धूमरेखां पश्यन् पर्वतो धूमवान् इति यद् ज्ञानं लभते तदेव पक्षधर्मता ज्ञानं। तदनन्तरं धूमो वह्निव्याप्यो वह्निव्याप्तिविशिष्टो वा इति व्याप्तिं स्मरति। ततः वह्निनिरूपित व्याप्तिविशिष्टो धूमः पर्वतवृत्तिः इति यद् ज्ञानं जायते तदेव परामर्शज्ञानं। तदनन्तरं च पर्वतो वह्निमान् इत्यनुमितिः जायते। तत्र पर्वतो धूमवान् इति ज्ञाने पक्षः पर्वतो धर्मो व्याप्यो धूमश्च धर्मः। तस्मात् व्याप्यो धूमेव पर्वतरूपपक्षस्य धर्मः। एतादृशी धूमे पक्षधर्मता विद्यते। अतएव व्याप्यस्य धूमादेः पर्वतादिपक्षवृत्तित्वं पक्षधर्मता। पक्षधर्मता ज्ञानम् एव व्याप्तिविशिष्टं सत् परामर्श रूपेण उत्पद्यते। इदानीं व्याप्तेः किं स्वरूपं तदुच्यते। व्याप्तिश्च यत्र धूमस्तत्राग्निः इति साहचर्यनियमः इत्यन्नम्भट्टपादाः। अर्थात् परामर्शगर्भे निर्दिष्टा व्याप्तिः का इति जिज्ञासायाम् उच्यते। यत्र यत्र धूमः तत्र तत्र अग्निः इति साहचर्यनियमो व्याप्तिः। साहचर्यनियमो नाम साध्यसाधनयोः सामानाधिकरण्यम्। अर्थात् वह्निधूमयोः सामानाधिकरण्यम्। येनानुमीयते स हेतुः। यद् अनुमीयते तत् साध्यं। यत्र धूमात् वह्निः अनुमीयते तत्र धूमो हेतुः वह्निश्च साध्यः। साहचर्यं नाम सामानाधिकरण्यम् एकाधिकरणवृत्तित्वं वा। तथा च नियमेन धूमव्यापक वह्निसामानाधिकरण्यं हेतुव्यापक साध्यसामानाधिकरण्यं वा व्याप्तिः। अवश्यं भावी यत्सामानाधिकरण्यं तदेव व्याप्तिरित्यर्थः। तत्र व्याप्तेः स्पष्टं लक्षणम् इदं भवति। हेत्वधिकरणवृत्त्यभावाप्रतियोगी साध्यसामानाधिकरण्यं व्याप्तिः इति सिद्धान्तलक्षणं। तत्र साध्यव्याप्यो हेतुः इत्यपि व्याप्तिस्वरूपम्। अस्य लक्षणं साध्याभाववद् आवृत्तित्वं व्याप्तिः इति पूर्वपक्षव्याप्तिः। व्याप्तेः स्वरूपनिरूपणानन्तरं कस्तावत् व्याप्तिनिरूपणानन्तरम् इदानीं परामर्शनिरूपणं क्रियते। कस्तावत् परामर्शः इति जिज्ञासायाम् उच्यते। व्याप्तिविशिष्टपक्षधर्मता ज्ञानं परामर्शः। यथा वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं परामर्शः। तज्जन्यं पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः इत्यन्नम्भट्टः। व्याप्तिप्रकारक पक्षधर्मता ज्ञानं परामर्शः। यथा वह्निव्याप्य धूमवान् अयं पर्वत इति विशिष्टवैशिष्ट्यावगाही ज्ञानं परामर्शः। व्याप्तिविशिष्टः वह्निव्याप्यः इति ज्ञानं तद्वैशिष्ट्यं धूमवान् अयं पर्वतः इति विशिष्टवैशिष्ट्यावगाही ज्ञानम् अयमेव परामर्शः। एतत् परामर्शजन्यं ज्ञानं पर्वतः वह्निमान् इति अनुमितिः। परामर्शजन्यं ज्ञानम् अनुमितिः इति अनुमितौ परामर्शस्य अपेक्षा भवति। तत्र को नाम परामर्शः इत्युच्यते।
व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं परामर्शः। यत्र यत्र धूमः तत्र तत्र अग्निः इति हेतुसाध्ययोः साहचर्यनियमो व्याप्तिः। हेतोः धूमादेः पर्वतादिपक्षवर्तित्वं पक्षधर्मता। व्याप्ति विशिष्ट धूमादिहेतुः पर्वतादिपक्षवृत्तिः इति ज्ञानं परामर्शः। तथा वह्निव्याप्यो धूमवान् अयं पर्वतः इति। तथा च उक्तं कारिकावल्यां व्याप्यस्य पक्षवृत्तित्व धीः परामर्श उच्यते इति। व्याप्तिविशिष्टस्य पक्षेण सह वैशिष्ट्यावगाहि ज्ञानं परामर्शः। स च व्याप्यः पक्षे इति ज्ञानं पक्षो व्याप्यवान् इति ज्ञानं वा। तत्र पक्षे व्याप्य इति ज्ञानात् पक्षे साध्यम् इत्याकारिका अनुमितिः, पक्षो व्याप्यवान् इति ज्ञानात् पक्षः साध्यवान् इत्याकारिका अनुमितिः जायते। द्विविधादपि परामर्शात् पक्षः साध्यवान् इत्येवानुमितिर्जायते इति केचन नव्याः। अनुमाने प्रथमं तावत् पक्षधर्मता ज्ञानं, ततः व्याप्तिस्मरणं, तदनन्तरं परामर्शज्ञानं, परामर्शानन्तरं च अनुमितिः जायते एष नियमः। यथा पर्वतो धूमवान् इति पक्षधर्मता ज्ञानं, धूमो वह्निव्याप्यः इति व्याप्तिस्मरणं, वह्निव्याप्य धूमवान् अयं पर्वतः इति परामर्शः, ततः पर्वतो वह्निमान् इति अनुमितिः भवति। पक्षधर्मता ज्ञानम् एव व्याप्तिविशिष्टं सत्परामर्शरूपेण पुनरुत्पद्यते। पक्षधर्मता ज्ञान परामर्शयोः अयमेव भेदो यत् परामर्शज्ञाने वह्निव्याप्यो धूमो विषयः, पक्षधर्मता ज्ञाने च धूमो वह्निव्याप्यत्वेन न गृह्यते। तथा हि वह्निव्याप्य धूमवान् इति परामर्शज्ञाने पर्वतो विशेष्यं, धूमः पर्वतस्य प्रकारः, व्याप्तिश्च धूमत्वं च धूमस्य प्रकारः। पक्षधर्मता ज्ञाने तु पर्वतो विशेष्यं, धूमः पर्वतस्य प्रकारः, धूमत्वमात्रं च धूमस्य प्रकारः। वह्निव्याप्तिस्तु नात्र धूमस्य प्रकारः। पक्षधर्मतायाः उत्पत्तिकाले व्याप्तिस्मरणाभावात् परामर्शज्ञाने तु वह्निव्याप्तिरपि धूमप्रकारत्वेन विषयो भवति इति ज्ञापनार्थम् उक्तम् अन्नं भट्टपादेन व्याप्तिविषयकं यत् पक्षधर्मता ज्ञानम् इति। व्याप्तिप्रकारक पक्षधर्मता ज्ञानं परामर्श इत्यर्थः। परामर्श निरूपणानन्तरं सम्प्रति अनुमानभेदः निरूप्यते। अनुमानभेद निरूपणप्रसंगे अनुमानं द्विविधमिति निरूपितं। तच्च प्रथमं स्वार्थानुमानम्, अपरं परार्थानुमानं च। स्वार्थानुमानं नाम पर्वतादौ धूमम् अवलोक्य स्वयमेव वह्नि अनुमिति ज्ञानं स्वार्थानुमितिः। तथा च पर्वतः धूमवान् इति धूमदर्शनं, ततः वह्निव्याप्यो धूमः इति व्याप्तिस्मरणं, ततः वह्निव्याप्य धूमवान् अयं पर्वतः इति परामर्शः, ततः पर्वतः वह्निमान् इत्यनुमितिः स्वार्थानुमितिः स्वयमेवानुमितिविधानात्। अपरं परार्थानुमानं, यत्तु स्वयं धूमात् अग्निम् अनुमाय परप्रतिपत्त्यर्थं पञ्चावयववाक्यं प्रयुज्यते तत्परार्थानुमानं। यथा पर्वतो वह्निमान् धूमवत्वात् यो यो धूमवान् स स वह्निमान् यथा महानशं, तथा च अयं तस्मात् तथा इति। अनेन प्रतिपादिताल्लिङ्गात् परोऽप्यग्निं प्रतिपद्यते इति तर्कसंग्रहः। अनुमाता याम् अनुमितिं स्वयमेव आत्मनि अनुभवति तामेव अनुमितिं परं पुरुषं प्रति बोधयितुं यदा पञ्चावयववाक्यानि प्रयुङ्क्ते यस्मात् परोऽपि अनुमितिम् अनुभवति सा अनुमितिः परार्थानुमितिः, तदेव परार्थानुमानं।
तदुक्तं तर्कसंग्रहे। यत्तु स्वयं धूमादौ अग्निम् अनुमाय परप्रतिपत्त्यर्थं पञ्चावयववाक्यं प्रयुज्यते तत्परार्थानुमानम् इति। एतेषु पञ्चावयववाक्येषु प्रथमं तावत् प्रतिज्ञावाक्यं। तच्च किं तन्निरूप्यते। प्रतिज्ञा हेतूदाहरणोपनयनिगमानि पञ्चावयववाक्यानि। तत्र प्रथमावयवः प्रतिज्ञा। पक्षे साध्यसम्बन्धबोधकं पक्षः साध्यविशिष्टः साध्यसम्बन्धी वा इति प्रतिपादनपरं वाक्यं प्रतिज्ञावाक्यं भवति। यथा पर्वतः वह्निमान् इति वाक्यं। पर्वते पक्षे वह्निसाध्यस्य सम्बन्धः अत्र प्रतीयते। द्वितीयं वाक्यं हेतुः। प्रतिज्ञावाक्यानन्तरं हेतुवाक्यं प्रयुज्यते। अयं हेतुः द्वितीयावयवरूपेण प्रसिद्धः। अनुमानवाक्येषु पञ्चम्यन्तं तृतीयान्तं वा लिङ्गबोधकं वचनं हेतुः भवति। यथा धूमात् धूमवत्वात् इति वा। तृतीयं तावद् वाक्यम् उदाहरणं। हेतुवाक्यादनन्तरम् उदाहरणवचनं प्रयुङ्क्ते। इदं तृतीयावयवरूपेण प्रसिद्धम्। उदाहरणं व्याप्तिविशिष्ट साध्यहेतुसपक्षबोधकं साध्याभावे हेतुभावो वेति व्याप्तिप्रतिपादकं वाक्यम् उदाहरणं। दृष्टान्तवचनम् उदाहरणं हेतुसत्त्वे साध्यसत्ता। यथा यो यो धूमवान् स स वह्निमान् यथा महानसम् इति उदाहरणं। यो यो वन्यभाववान् स स धूमाभाववान् यथा जलहरदः इति। चतुर्थं तावत् प्रतिज्ञावाक्यम् उपनयवाक्यम्। अत्र यो यो धूमवान् स स वह्निमान् इत्यत्र महानसदृष्टान्तद्वारा धूमसत्त्वे वह्निसत्त्वम् इति अन्वयव्याप्तेः प्रतिपादनं कृतम्। अथ च यो यो वन्यभाववान् स स धूमाभाववान् इत्यत्र हर्ददृष्टान्तेन वन्यभावे धूमाभाव इति व्यतिरेकव्याप्तेः प्रतिपादनं विहितं। व्याप्तिविशिष्ट लिङ्गप्रतिपादकं वचनम् उपनयः। अत्र पक्षेण सह व्याप्तिविशिष्टस्य हेतोः सम्बन्धः प्रतिपाद्यते। अयम् उदाहरणवाक्यानन्तरं चतुर्थावयवरूपेण प्रसिद्धः वह्निव्याप्य धूमवान् अयं पर्वतः इति वचनम् उपनयः। अत्रैव पर्वते पक्षधर्मज्ञानम् अर्थात् व्याप्यवान् पक्षः पक्षधर्मज्ञानम् उपनयः। पञ्चमम् अन्तिमं च वाक्यं निगमनं। पञ्चावयवेषु अन्तिममिदम्। उपनयनानन्तरम् अस्य प्रयोगः। साध्यव्याप्यहेतुमत्वात् पर्वतः साध्यवान् इति वचनं निगमनं। हेतुसाध्यवत्तया पक्षप्रतिपादकं वचनं निगमनं। यद्वाक्यं व्याप्तिपक्षधर्मताविशिष्टस्य हेतोः सामर्थ्येन पक्षस्य साध्यवत्वं प्रतिपादयति तन्निगमनम्। एतेषां पञ्चावयववाक्यानां पृथक् पृथक् प्रयोजनं प्रसिद्धं। पक्षज्ञानं प्रतिज्ञायाः प्रयोजनं, लिङ्गज्ञानं हेतोः प्रयोजनं, उदाहरणस्य प्रयोजनं व्याप्तिज्ञानं, पक्षधर्मताज्ञानम् उपनयस्य प्रयोजनम्, अबाधितत्वम् असत्प्रतिपक्षत्वं च निगमनस्य प्रयोजनं भवति। इदानीं पञ्चावयववाक्यानां निरूपणानन्तरं त्रिविधलिङ्गानां निरूपणं क्रियते। अनुमितौ पक्षसाध्यहेतवो भवन्ति। प्रत्यक्षहेतुं दृष्ट्वा तत्सम्बन्धि अप्रत्यक्षं साध्यम् अनुमिनन्ति विपश्चितः। तात्पर्यमिदं हेतुज्ञानेन साध्यज्ञानं भवति। अत्र हेतुपदेन कारणं न बोधनीयम् अपितु कार्यं प्रति साध्यजनकं भवति। कार्यं प्रत्यक्षं दृष्ट्वा अप्रत्यक्षं कारणम् अनुमिनन्ति। एतेन कार्यमेव हेतुपदेन अत्र प्रयुज्यते अप्रत्यक्षसाध्यज्ञानाय। साध्यज्ञानं प्रति हेतुज्ञानम् अपेक्षितं भवति।
अतः ज्ञानविषयतया कार्यं हेतुत्वेन प्रयुज्यते न तु साध्यस्य जनकतया। जनकस्तु साध्य एव। साध्यस्य ज्ञानं प्रति कार्यज्ञानम् अपेक्षितं भवति। अतः ज्ञानविषयतया कार्यं हेतुपदेन व्यवह्रियते। पर्वतः वह्निमान् धूमात् इत्यत्र धूमज्ञानात् वह्निज्ञानं भवति। वह्निज्ञानबोधकतया धूमः हेतुपदेन प्रयुज्यते। हेतुरेव लिङ्गपदेन व्यपदिश्यते। लिङ्गं नाम लीनम् अप्रत्यक्षं साध्यं गमयति बोधयति यस्मात् तल्लिङ्गं। लिङ्गमेव हेतुः। स च हेतुः त्रिविधः। अन्वयव्यतिरेकी, केवलान्वयी, केवलव्यतिरेकी च। तत्र प्रथमः अन्वयव्यतिरेकी हेतुः। अन्वयव्यतिरेकी पदार्थः अन्वयेन भावेन व्यतिरेकेण अभावेन च जातिमत् यल्लिङ्गं तदन्वयव्यतिरेकी लिङ्गं हेतुः इत्यर्थः। पर्वतः वह्निमान् धूमात् अत्र धूमहेतुः अन्वयव्यतिरेकी हेतुः उच्यते। यतोहि वह्निसाध्यक धूमहेतुकव्याप्तिः अन्वयव्याप्तिः व्यतिरेकव्याप्तिश्च विद्येते। यत्र धूमः तत्र वह्निः यथा महानसम् इत्यन्वयव्याप्तिः। अन्वयव्याप्तेः लक्षणं वन्यभाववत् अवृत्तिधूमः इति। व्यतिरेकव्याप्तेः लक्षणं साध्याभावसाधिकीभूताभावाप्रतियोगित्वं व्यतिरेकव्याप्तिलक्षणं। यत्र यत्र धूमः तत्र तत्र वह्निः यथा महानसम् इति अन्वयव्याप्तेः उदाहरणं। यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः यथा जलह्रदः इति व्यतिरेकव्याप्ति उदाहरणं। यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः यथा जलह्रदः इति व्यतिरेकव्याप्तेः उदाहरणम्। अन्वयो भावः व्यतिरेको अभावश्च। अन्वयो नाम अन्वयव्याप्तिः, व्यतिरेको नाम व्यतिरेकव्याप्तिः। अर्थात् वह्निसाध्यं प्रति धूमहेतुः अन्वयव्यतिरेकी हेतुः भवति। द्वितीयस्तावद् हेतुः केवलान्वयी हेतुः। अन्वयेन भावेन एव व्याप्तिमत् हेतुः केवलान्वयी हेतुः। अर्थात् येन हेतुना अन्वयव्याप्तिरेव भवति न तु व्यतिरेकव्याप्तिः, स केवलान्वयी हेतुः। यथा घटोऽभिधेयः वाच्यत्वात् अत्र अभिधेयत्वं साध्यं वाच्यत्वं हेतुः। यत्र यत्र वाच्यत्वं तत्र तत्र अभिधेयत्वं यथा पटः इत्यादि अन्वयोदाहरणं तु भवति, किन्तु व्यतिरेकोदाहरणं तु न सम्भवति, यतोहि अभिधेयत्वाभावात्। अर्थात् यत्र अभिधेयत्वं नास्ति इति प्रयोगः न भवति, यतः सर्वत्र अभिधेयत्वस्य विद्यमानत्वात्। केवलान्वयित्वस्य लक्षणम् एव इदम् अत्यन्ताभावाप्रतियोगित्वं केवलान्वयित्वं। घटः अभिधेयः अत्र अभिधेयत्वं साध्यं, साध्याभावः अभिधेयत्वाभावः, स च अभावः अभिधेयत्वं नास्ति इति प्रयोगेण ज्ञातुं शक्यते। किन्तु सर्वत्र अभिधेयत्वस्य विद्यमानत्वात् अभिधेयत्वं नास्ति इति प्रयोगः प्रयोक्तुं नार्हति। अतः व्यतिरेकव्याप्तिः केवलान्वयिनी हेतौ न सम्भवति। केवलं यत्र यत्र हेतुः तत्र तत्र साध्यम् इति अन्वयव्याप्तिमत् यो हेतुः अर्थात् लिङ्गं स हेतुः केवलान्वयी हेतुः। अन्तिमश्च हेतुः केवलव्यतिरेकी हेतुः। व्यतिरेकेण केवल अभावेन व्याप्तिमत् हेतुः केवलव्यतिरेकी हेतुः। व्यतिरेकी हेतौ अन्वयोदाहरणं न भवति, केवलं व्यतिरेकी उदाहरणम् एव भवितुं शक्यते। यथा पृथिवी श्वेतर्भिन्ना गन्धवत्वात् अत्र पृथिवीपक्षः, श्वेतर्भेदः साध्यं, गन्धो हेतुः। श्वेतर्भिन्ना इत्यत्र श्वेतर्भेदाश्रयत्वं मननीयं। स्वशब्देन पृथिवी गृह्णीया, श्वेतरशब्देन पृथिवीतरजलादयः गृह्णीयाः भवन्ति। तेषां श्वेतरजलादीनां भेदः पृथिव्यां श्वेतर पृथिवीतर जलादिभेदोऽपि विद्यते, स एव साध्यः। किन्तु अत्र यत्र यत्र गन्धः तत्र तत्र श्वेतरभेदः इति व्याप्तिः न सम्भवति उदाहरणाभावात्। यतोहि
सर्वा अपि पृथिवी पक्षत्वेन गृह्णात् सपक्षाभावात् अन्वयदृष्टान्तः न संभवति, अतः व्यतिरेकव्याप्तिरेव अत्र विद्यते। यत्र श्वेतर्भेदाभावः तत्र गन्धाभावः यथा जलादिकम् इति। श्वेतर्भेदसाध्यक पृथिवीपक्षक गन्धहेतुकव्याप्तिः व्यतिरेकव्याप्तिः अर्थात् केवलव्यतिरेकव्याप्तिः। सर्वस्यापि पृथिव्याः पक्षत्वेन सपक्षाभावात् अन्वयदृष्टान्ताभावः, अतः अत्र केवलव्यतिरेकी व्याप्तिः इति। इदमपि हेतौ विचारणीयम्। अन्वयव्यतिरेकी सद्धेतुः पञ्चरूपोपपन्नो भवति। पञ्चरूपाणि एतानि: पक्षसत्वं, सपक्षसत्वं, विपक्षासत्वं, असत्प्रतिपक्षत्वं, अबाधितत्वं च। यथा पर्वतः वह्निमान् धूमात्, अत्र वह्निः साध्यः, पर्वतः पक्षः, धूमो हेतुः। स च धूमः पर्वते पक्षे सत्वं, सपक्षे महानसेऽपि सत्वं, विपक्षे जलहृदाौ असत्वम्, असत्प्रतिपक्षत्वम्, अबाधितत्वमपि विद्यते। अतः पञ्चरूपोपपन्नं धूमलिङ्गम् अन्वयव्यतिरेकिः विद्यते। अथ च केवलान्वयी हेतुः चतुरूपोपपन्नो भवति, तस्य विपक्षासत्वात्। विपक्षासत्वमिति रूपस्य असिद्धिः। अभिधेयः वाच्यत्वात् इत्यादौ अभिधेयत्वाभावाभावात् विपक्षासत्वं न संभवति। एवं केवलव्यतिरेकी हेतौ अपि चतुरूपोपपन्नत्वं न विद्यते। एतेषु त्रिषु लिङ्गेषु प्रथमे पञ्चरूपोपपन्ने अन्वयव्यतिरेकी हेतौ यदि पञ्चरूपेषु कस्यापि रूपस्य अभावः भवति चेत् स असद्धेतुः भवति, ततः स हेत्वाभासः उच्यते। कामं सपक्षसत्वं न भवेत्, पक्षसत्वं न भवेत्, विपक्षासत्वं न भवेत्, असत्प्रतिपक्षत्वं न भवेत्, अबाधितत्वं च न भवेत्, तादृशो हेतुः असद्धेतुः प्रतिपद्यते। एवं केवलान्वयिनी चतुरूपोपपन्ने हेतौ लक्ष्यातिरिक्त चतुर्थरूपेषु कतमस्यापि रूपस्य अभावात् असद्धेतुः भवति। एवं केवलव्यतिरेकी हेतवपि ज्ञेयं। तत्र सपक्षसत्वं विहाय शेषाणि चतुरूपाणि आवश्यकीयानि, तेषु कतमस्यापि रूपस्य अभावात् असद्धेतुः भवति। पत्रेऽस्मिन् अनुमानप्रमाणज्ञानाय यदावश्यकं व्याप्तिज्ञानं, परामर्शज्ञानं, पक्षधर्मताज्ञानम् एतेषाम् अत्र निरूपणं कृतं। यतः अनुमानप्रमाणे हेतूनामपि ज्ञानम् आवश्यकं भवति, तच्च हेतु त्रिविधम्: अन्वयव्यतिरेकी, केवलान्वयी, केवलव्यतिरेकी। अतः अस्मिन् पत्रे एतेषां लिङ्गत्रयाणामपि स्पष्टरूपेण प्रदर्शनं कृतं। सहैव अत्र अनुमानाय अपेक्षितं ज्ञानं भवति पञ्चावयवज्ञानं। यदा परेषाम् अन्येषां कृते अनुमितेः सम्पादनं क्रियते, अन्येपि अनुमितिं गृह्णन्तु, अन्येपि अनुमितिं जानन्तु, यदा इयं प्रक्रिया क्रियते तदा पञ्चावयववाक्यानाम् आवश्यकता भवति। तेषां प्रतिज्ञा, हेतु, उदाहरण, उपनय निगमनानां पञ्चावयववाक्यानामपि अत्र विस्तरेण निरूपणं कृतं। यतः अनुमानप्रमाणस्य सम्यक् बोधः तावन्न भवति यावद् अनुमानप्रमाणघटिकीभूतानां पक्षधर्मताज्ञानं, व्याप्तिज्ञानं, परामर्शज्ञानं सम्यग् रूपेण न भवति। अतः अस्मिन् पत्रे विस्तरेण व्याप्तेः यत् स्वरूपं तर्कसङ्ग्रहे कृतं, यत्र हेतुः तत्र साध्यम् इत्यस्य निरूपणम् अत्र विहितम्। अथ च सहैव पक्षधर्मतायाः स्वरूपं तदपि अत्र निरूपितम्। अनन्तरं व्याप्तिविशिष्टवैशिष्ट्यावगाहिज्ञानं यत् परामर्शः, तस्य परामर्शस्यापि ज्ञानम् अत्र निरूपितमस्ति। यतः व्याप्तिज्ञानं, ततः परामर्शज्ञानं, तदनन्तरमेव
अनुमितेः बोधः भवितुं शक्यते। धन्यवादः।